स्तोत्रम् शान्तं पद्मासनस्तं शशिधरमुकुटं पञ्चवक्रं त्रिनेत्रं सूलं वज्रं च खड्गं परशुमवयदं दक्षभागे वहन्तं नागं पासं च घण्टां प्रलय शाङ्कुसंवामभागे नानालङ्कारयुक्तं स्फटिकमणनिभं पार्वतीशं नमामि ॐ स्थिरस्ताणुप्रभुभीमं प्रवरोवरदोवरः शर्वात्मा सर्वविख्यातः सर्वसर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणा यक्ष सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः संसानवासी भगवान् खच रोगोचरोर्दनः अविवाद्यो महाकर्म तपस्वीभूतभावनः उन्मत्तवेषप्रपच्छन्न सर्वलोकप्रजापतिः महारूपो महाकायो ब्रशरूपो महायशा महात्मा सर्वभूतात्मा विश्वरूपो महाहनु लोकपालोऽन्तर्हित आत्माप्रसादो हर्यगर्धभि पवित्रं च महास्यैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रः सूर्यः सनीकेतु ग्रहो ग्रहपतिर्वरः अत्ररत्रा नमस्कर्ता मृगवाणार्पणो नगः महातपा महातपाघोरतपा अदिनूदीनसाधकः संवत्सर्करो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महावीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठः उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासा काम एवच मन्त्रवित्परमो मन्त्रः शर्वभावकरो हरः कमण्डलूधरो धन्वी बाणहस्तः कपालवान् असनीशतग्नि खड्गी पट्टिसी चायुधि महान् सुब्रहस्तः सुरूपश्च तेजस्तेजस्करोनिधिः उष्णीसी च सुवक्रश्च उदग्रो विनतास्तथा दीर्घ्रश्च हरिकेशश्च सुतीर्थकृष्ण एव च सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्दपि ऊर्ध्वरीत्वा ऊर्ध्वलिङ्गर्ध्वस्वायी नभस्तलः त्रिजटिचीरवासश्च रुद्रः सेनापतिर्विभु अहश्चरो नक्तचरस्त तिग्मन्यु सर्ववर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च अर्धचन्द्राम्बरावृतः कालयोगी महानाद सर्वकामश्चतुष्पथः निशाचरः प्रीतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गति नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपापासो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो हतन्द्रियः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः का। दक्षयागापहारी च सुसहो मध्यस्तथा तेजोपहारी बलः मुदितोऽर्थोजितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः नन्यग्रोधरूपो नन्यग्रोधो वृक्षकर्णस्थितिर्विभुः महाकायो महाकायुमहानन विश्वक्षेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यस्वसाहाय्यकर्मकालवेत् विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः हुतासनसाहाय्यश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयकालवेत् ज्योतिषां नयनं सिद्धं सर्वविग्रह एव च सिखे मुण्डे जटि ज्वाले वेणवी पणवी ताली खली कालकटङ्कटः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभाग सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भव बलचारी च चा, महीचारीस्तुस्तथा शर्वतूर्यनिनादी च सर्वात्योद्यपरिग्रह व्यालरूपो गुणावासी गुहो त्रिदस्त्रिकालधि त्रिदस्त्रिकालधिकर्म सर्वबन्धवमोचनः बन्दनस्तु सुरेन्द्राणां युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वाशा शर्वसाधुनिषेविता प्रसस्कन्दनो विभायज्ञो अतुल्यो यज्ञभागवेत् सर्ववास सर्वचारी दुर्वासा वासवोमर हैमो हेमकरो यज्ञ सर्वधारीधरोत्तमः लोहिताक्षो महायक्षस् विजयाक्षो विशारदः सङ्ग्रहो निग्रहकर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहली सर्वकामदा सर्वकालप्रसादाश्च शुबलो बलरूपधृ सर्वकामवरश्चैव सर्वदा सर्वतोमुखः आकाशनिर्विरूपश्च निपाति ह्यवंशखगः सुरादित्यो बहुरश्मिसुवर्चसि वसुवेगो महावेगो मनोवेगो निसाचरः सर्ववासी श्रियावासी उपदेशकरो कर मुनिरात्मनिरालोकः शम्भगश्चैव सहस्रद पक्षी च पक्षरूपश्च अतिदीप्तो विषाम्पतिः उन्मादो मदनः कामो अर्थकरो यस वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः महर्षिश्च सिद्धार्थसिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणु मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवां पतिः वज्रहस्तश्च विष्कम्भी चमुस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवेत् ईशानईश्वरः कालो निशाचारी नाकभृत् निमित्तस्तो निमित्तं च नन्दनिर्दित्यकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मापितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः शुराध्यक्षो योगाध्यक्षो योगावः बीजाध्यक्षो बीजकर्ता अध्यायात्मनुगतो बला इतिहासङ्कल्पश्च गौतमोऽथ निशाकर दम्भो यदम्भो वैदम्बो वश्यो वशकरः कलिः लोककर्ता पशुपतिर्महाकर्ता यनौषधः अक्षरं परमं ब्रह्मा बलवच्छक्रु एव च नेतिर्ह्यनीतिं शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रजेत् वेदकारो मन्त्रकारो विद्वान् शमरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः विषणः शङ्करो नित्य वर्चस्वी धूम्रकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रः स्वस्तिदं स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महागश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायसा महामूर्धा महामात्रो <Sanye> निशालयः महातङ्को महाकर्णो महोषष्ठश्च महाहनु महानाशो महाकम्बुर्महाग्रीवशमसानभाक् महावक्षामहोरस्को महा यन्तरात्मा मृगालयः लम्बनो लम्बितो षष्ठश्च महामायः पयोनिधिः महादन्तो महादृष्टो महाजिह्वो महामुखः महानको महारोम महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रयतो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिर्व्रक्षकारो व्रक्षकेतुर्नलो वायुवाहनः गण्डलीमेरुधामा च देवाधिपतिरेव च अथर्वशीर्षशमास्य ऋक्सहस्तापि यजुः पातु भुजोगुह्य प्रकाशो जङ्गमस्तथा प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः कनकच्छविः नाभिर्नन्दिकरो भावा पुष्करस्तपति स्थिरः द्वादशस्त्रासनाश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः शगणो गणकारश्च भूतवाहनसारथिः भस्मसयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रीशुक्लसम्पन्नः सुचिरभूतनिसेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वर विशालशाखास्ताम्रगोष्ठो यम्बुजाजलसुनिश्चिलः कपिलः कपिलः शुक्लः आयुष्यैव परोपरः परः गन्धर्वो यदितिस्ताक्ष्यं सुविज्ञेयः सुरा सुसारदः सुविज्ञेयः सुसारदः परश्वधायुधो देवो यनुकारीषुबान्धवः तुम्बकवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो यनन्दिति शर्वाङ्गरूपो मायाविसुहृदोहनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः सयज्ञारी सकामारिर्महादृष्टो महायुधः बहुधानिन्दितः सर्वः शङ्करसङ्करो घनः अमरेशो महादेवो विश्वदेवासुरारिः अहिर्बुध्योऽलाभ्यश्च चेकितानो हविस्तथा अजे कपाश्च कापाली त्रिशङ्कुजितशिव धन्वन्तरी धूम्रकेतु स्कन्दो वैष्णवस्तथा धाता शक्रश्च विष्णुश्च मित्रत्वष्टा ध्रुवोधरः प्रभावः सर्वगोवायुर्यमा सवितारवि कुशङ्कुश्च विधाता च माधाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावः पद्मनाभो महागर्भश्चक्रवक्रो निलो नलः बलवाचोपशान्तश्च पुराणा पुण्यचुरु कुरु कर्ता कुरु कुरुभूतो कुरु गुणो सदः सर्वसंयो दर्भचारी सर्वेषां प्राणिनां पतिः दैवदैवः शुकांसक्त सत्सत्त्वसरत्नवित् कैलासगिरिवासी च हिमवद्रीगिरिसंशयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकीवृक्षो बकुलश्चन्दनश्छन्दः सारग्रीवो महो सिद्धार्थकारी महोषदः छन्दो व्याकरणोत्तरः शिङ्गनादः शिङ्गद्रष्टा शिङ्गवः वा, सिङ्गवाहना प्रभावात्मा जगत्कालस्तथा लोलोकहितस्तरुः सारगोनवचक्राङ्गः केतुमा केतुमालीशभावनः भूतालयो भूतपतिर्होरामन्त्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघसंयतो ह्यस्व भोजनः प्राणधारकः धृतिमान्मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपाली गोपतिर्गामो गोचर्म वसनो हरिः हिरण्यबाहुश्च तथा गुहापालप्रवेशिनां प्रकृष्टारिमहार्हर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःशक्तो रतिर्नर महागीतो महानृत्यो यप्सरोगणसेवितः महाकेतुर्महाधातुर्नेकसानुचरश्चल आवेदनील आदेशः सर्वगन्धसुखावः तोरणस्तारणो वातः परिधीपति खेचर संयोगो वर्धनुवृद्ध अतिवृद्ध गुणाधिक नित्य आत्मसहायश्च देवाशुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्णवः आषाढस्य ध्रुवो ध्रुवोऽर्थहिरणो हर वपुर्रावर्तनुमानिभ्य वसुश्रेष्ठो महापथः शिरोहारि विमर्शश्च सर्वलक्षणलक्षितः अध्यक्षश्च रथो योगी च सर्वयोगी महाबलः सामा मामानयो महारथ निर्जीवो जीवनो मन्त्रः शुभाक्षो बहु कर्कषः रक्तांगो रक्ताङ्गो महारणवनिपानवित्मूलम् विशालो ह्यमृतो व्यक्ताव्यक्तस्तपो निधि आरोहणोधिरोहश्च शीलधारी महायश सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनो वधः न्यायन्निवर्णपर्णः पादः पण्डितो यचलोपमः बहुमालो महामालः शशिहर्षुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदय त्रिलोचनो विषण्डाङ्गो मणिविद्धो जटाधर विन्दुर्विसर्गशुमुखः सरः सर्वायुधा सः निवेदनः सुखा जातः शृङ्गधारो महाधनुः गन्धपाली च भगवानु उत्थान सर्वकर्मणां मन्थानो बहुलो वायुः शकलः सर्वलोचन तालस्ताल करस्थाली ऊर्ध्वसंहननो महान् छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डीकुण्डीविकुर्णवः हर्यक्षककुभो शतजिह्वा शतजिह्वासहस्रपाद सहस्रमूर्धा देवीन्द्रः शर्वदेवमयो गुरुः सहस्रबाहू सर्वाङ्गः शरण्य सर्वलोककृत् पवित्रं तिक्कुमन्त्रं कनिष्ठं कृष्णपिङ्गलः ब्रह्मदण्डर्विनिर्माता शतग्निपापशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गर्भस्त्रीब्रह्मकृत्वर्मी ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपौ नैकात्मा तिक्मतेजास्वयं भुजः मनोजवः चन्दनीपद्मनालग्र सुरभ्योतरणो नरः कर्णिकारमहास्रग्वि नीलमौलिपिनाकधृत् उमापतिरुमाकान्तो जह्नवीधृतमाधवः वरो वराहो वरदो वरेण्यशुमहास्वनः महाप्रसादो दमनः शत्रुः पीपात्मा परमात्मा च प्रयतात्मा प्रधानदृक् सर्वपार्श्वमुखश्चत्रो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोप्रश्वेश्वरः साध्यर्शिवसुरादित्यो विवाश्वान् शवितामृतः व्यासः सर्गः सुसक्षेपो विस्तरः पर्ययो नर ऋतुः संवत्सरो मासः पक्षसाङ्ख्यं समापनः कालाकाष्ठा लवा मात्रा मुहूर्ताः सभाषणः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाध्यस्तु निर्गमं सद्यवक्तं वक्तव्यं पिता, माता पिता स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं निर्वाणं हृतनश्चैव ब्रह्मलोकः परागतिः गतिः देवाशुर्विनिर्माता देवाशुरपरायणः देवाशुरगुरैर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणी देवातिदेवो देवर्षि देवाशुर्वरप्रदः देवासुरेश्वरो विश्व देवाशुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवतात्मा उसम्भवः उद्भीतिविक्रमो वैद्यो विरजो निरजोमरः इष्टो हस्तीश्वरो व्याघ्रो देवशिङ्गो विबुधो अग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः संयुक्ता शोभनो वज्रे प्रशानां प्रभवोऽव्ययः गुहाकान्तो निजं सर्गः पवित्रं सर्वपावनः शृङ्गे शृङ्गप्रियो स्रेंग बभ्रु राजराजो निरामयः अभिराम सुरगणो विराम सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थ सिद्धभूतार्थोऽचिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो विमानविमुक्तोमुक्ततेजाश्च श्रीमान् श्रीवर्धनु जगत्